வால்மீகிராமணம் சுந்தரகாண்டம் ஏகவிம்ச तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्ता दीन स्वरा दीनं प्रत्युवाच दुक्कार्ता दुःखार्ता रुदती सीता वेपमाना तपस्विनी चिन्तयन्ती वरारोह पतिमेव पतिव्रता नृणामन्तरतः कृत्वा प्रत्युवाच शुचिस्मता निवर्तय मनो स्वजने प्रि प्रियता मनः मां प्रार्थयितुं युक्तस्त्वं सिद्धिमिव पापकृत् अकार्यं न मया कार्यमेकपत्न्या विरार्हितं विगार्हितं कुलं सम्प्राप् पुण्यं कुले महति जातया एवमुक्त्वा तु वै देही रावणं यशस्विनी रावणं पृष्ठतः कृत्वा परभार्या सती तव साधु धर्ममवेक्षस्व साधुर साधुत्वरं त्वरं साधुत्वतं साधुत्वरतं चर साधु धर्ममेव साधु साधुव्रतं चर यथा तव यतान्येषां रक्षया दारा निशा चर कृत्वा स्वेषु दारेषु रम्यताम् अतुष्टं स्वेषु दारेषु चपलं चपलेन्द्रियम्

वचो मिथ्या प्रणीतात्मा पत्यमुक्तं विचक्षणैः राक्षसानामभावाय त्वं वा न प्रतिपद्यसे अकृतात्मानमासाद्य राजानं मनये रतं समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च तथैव त्वां समासाद्य लङ्कां रत्नै रत्नौ गज सङ्कुला अपरादात्त

ऐश्वर्येण धनेन वा अनन्या राघवे नाहं भास्करेण यथा प्रभा उपदाय भुजं तस्य लोकनाथस्य सत्कृतं कथं नामोपदास्यामि भुजमन्यस्य कस्यचित् अहम मौपक, उप अहम उपईकी भार्य तस्वरापते व्रत व्रत स्नात विद्यव विप्रस्य विदितात्मन साधुरा वन राण मन दुखिता वने वासी तया साधम करेन्वेन गजाधिप मित्रमौपयिक कर्म रामस्थान परी पती परीपता बंदम

स्ति भवेस्ति संदाय रगुतमे अथा अन्यतात्वम कुण परा परां च पदम वजेत वजेत वज्रमुत्सृष्टं संक्रुद्धो लोकनाथ स राघवः रामस्य धनुषशब्दं श्रोष्यसि त्वं महास्वनं शतक्रतु विसृजृ विसृष्टस्य निगो निर्घोष

वरगान अपनेश्यति माम बर्ता त्वत्त शीघ्रमरिंदमः असुरेभ्य श्रियम दीप्ता विष्णु स्त्रीबिरिवक स्ताने निहते रक्ष अशक्तेन त्वया रक्षः कृतमे तत् दसाधु वै आश्रमं तत्प्र तत्तयो शून्यं प्रविश्य नरसिंहयो गोचरं गतयो भ्रात्रो रपनीता त्वया धमः त्वया धम नहि गन्धमुपा उपाध्याय राम लक्ष्मण योत्स्वया शक्यम संदर्शने स्थातुं शुना तस्यते विग्रहे ताभ्यां युग युगग्रहनं मस्तिरं वृत्रस्ये वेंद्र बाहुभ्यां बाहोरे कस्य विग्रहे क्षिप्रं तवसनातोमे सनातो मे वादि प्राण न कुबेरस्य गिरी कुबेर गलो वा वरुण से दशरथे दशरतेर्मी मोक्षसे महाद्रुम मह कालिव इशे श्रीमद् राये वाल्मीकिये आदि का्ये सुंदरकांडे एकविंशः सर्गः